श्री स्वामी समर्थ श्री गणपति स्तोत्र श्री गणेशाय नमः नारद उवाच प्रणम्यं शिरसा देवं गौरी पुत्रं विनायकं भक्तावासं स्मरे नित्यं आयुः कामादसितेये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्ण पीङ्गाक्षं गजवक्रं चतुर्थं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णथाश्रमं नवं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशैतानि नामानि त्रिसन्यं यः पठे नरा न च विघ्न भयं तस्य सर्वसिद्धिकरं प्रभु विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते नति जपेद्गणपति स्तोत्रं सिद्धिं च लभते नात्र संशया अष्टेभ्यो ब्राह्मणेभ्यश्च लिखित्वा तस्य विद्या भवेत् सर्वा गणेशस्य का तातः इति श्रीनारदपुराणे सङ्कटनाशन्नाम श्री गणपतिस्तोत्रम् सम्पूर्णम्